चंद्रचूड़ं त्रिनेत्रं विविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। स्वामी उत्साह प्रणाम प्रणामन्ते स्वामी नारायण नारायण। ततो नानिबन्धनो विचारः अनिबन्धनः विचारः नास्ति अर्थात् विचारे निबन्धनः भवति। तद्विचारे पुरुषार्थाकाङ्क्षी अत्र वाक्यानां सूक्ष्मोपासना बहुत तदा दहरादि विद्या विधायकानां च परस्पर विरोधाभासः। कथं विरोधाभासः? तत्र स्थूल ज्योतिष्टोमादि विधायकानां वाक्यानां यावज्जीवम् अग्निहोत्रं यावज्जीवं किं वर्तते तद् वाक्यं वर्तते। और स्थूल उपासना पराणां ज्योतिष्टोमादि विधायकानां सूक्ष्मोपासन भूत दहर विद्यादि विधायकानां च परस्पर विरोधाभासः फलभेदः वर्तते। ज्योतिष्टोमादीनां यत् फलं भवति दहर विद्यादि उपासकस्य तत्फलं तद्भवति तद्भवति उपासनया ब्रह्मलोक प्रतिपत्तिकरः देवयानेन ब्रह्मलोक प्रतिपत्तिकरः भवति उपासना। दहर विद्या विधायकानां च परस्पर विरोधाभासं पश्यन् तद्विचारे पुरुषार्थाकांक्षी पुरुष स्वयमेव प्रवर्तते। तत्र किं तावत् प्राप्तं मुख्यं किम् अर्थित्वमेव। येन यः पुरुषार्थम् इच्छति स पुरुषः स्वयमेव तत्र तस्मिन् प्रवर्तते। स्थूल विचारे विचारद्वयोः अत्र भङ्ग्या ज्योतिष्टोमादि विधायकानां वाक्यानां भवति स्थूलत्वं दहरादि विद्यानां सूक्ष्मत्वं। ब्रह्मविचार कर्मविचारयोः स्वयमेव पुरुषः प्रवर्तते। ततो नानिबन्धनो विचारः वादिना एवं प्रोक्तं। ननु श्रोतव्य इति वाक्येन वेदान्तश्रवणं साक्षात् विधीयत। अनेन वेदान्तश्रवणं साक्षात् विधीयते इति वाक्यं वर्तते। तो कथमेवं यत् विचारः निबन्धनः न भवति इति चेत् विधिवत् प्रयोजकरूप सम्पत्त्यभावात् तदा हि वेदान्तश्रवणं न पूर्वविधिगोचरः। यदि श्रोतव्य इति वाक्येन वेदान्तश्रवणं साक्षात् विधीयते अस्य उच्यते यत् वेदान्तश्रवणम् अपूर्वविधिगोचरः नास्ति। कथं नास्ति? प्राप्तत्वात्। प्राप्तिश्च वेदान्तश्रवणं विषयोपात्त अवगति साधनम। प्राप्तिर्नाम विषयोपात्त अवगति साधनम शास्त्र श्रवणत्वात् वैद्य शास्त्र श्रवणात् इत्यादिभिः। शास्त्र श्रवणत्वात् विषयोपात्त अवगति साधनम प्राप्तिः। शास्त्र श्रवणत्वात् शास्त्रस्य वैद्य शास्त्र श्रवणवत् इत्यादिभिः। न चास्य नियम विधिगोचरत्वम् अस्य अपूर्व विधिगोचरत्वं नास्ति। तदनन्तरं नियम विधिगोचरत्वमपि नास्ति। कस्य? श्रवणस्य। श्रवणविधान श्रोतव्य इत्यस्य अवधातादिवत् कस्यचित् दृष्टफलस्य उपायान्तरस्य प्राप्तेः अवघातादिवत्
अवघातादिवत् कस्यचित् दृष्टफलस्य उपायान्तरस्य अदृष्टत्वात् अप्राप्ते नियमविधिगोचरत्वं नास्ति। नियमविधिगोचरः भवति यत्र दृष्टफलत्वं व्रीहि इत्यनेन वितुषीकरणं दृष्टफलं भवति। तद्वदस्य कश्चित् दृष्टफलं नास्ति। अपूर्वविधिः नास्ति, नियमविधिः नास्ति, अपूर्वविधिः नास्ति, अपरः किं नियमविधिः नास्ति और परिसंख्यानविषयत्वम् अपि नास्ति वेदान्तश्रवणस्य। एवं हि वेदान्ता श्रोतव्या एव नाध्येतव्या इति पर्यवस्यते। यदि परिसंख्यानविधिः स्यात् तथा सति अनधीत वेदान्तानां विचारायोगात् अनधीत वेदान्तानां विचारायोगात् अर्थासंभवः। तत्र अनधीत वेदान्तानां विचारे पूजित विचारे मीमांसादौ तेषां योग्यता न भविष्यति। विचारायोगात् सति अनधीत वेदान्तानां विचारायोगात् पुरुषार्थः संभवः। तेषां पुरुषार्थः न भविष्यति, न संभविष्यति। यदि वेदान्तश्रवणस्य परिसंख्यापरत्वं कर्मकाण्डश्रवणनिषेधपरत्वं परत्वरूपम् इति विचारः, तदा विचाराभावात् कर्मानुष्ठानः संभवः। वेदान्तश्रवणस्य परिसंख्यापरत्वं कर्मकाण्डश्रवणाः निषेधपरत्वरूपं यदि स्यात् रूपम् इति विचारः, तदा विचाराभावात् कर्मानुष्ठानः संभवः। कर्मानुष्ठानेपि कर्मविचारः अपेक्षते एव। तदभावे चित्तशुद्ध्याभावात् कर्मानुष्ठानं न भविष्यति, चित्तशुद्धिर्न भविष्यति, तेन ज्ञानं नैव उत्पत्स्यति। तस्मात् पूर्वोक्तम् एव समीचीनम्। ततः सकल चिदचिद प्रपंचाकार परमशक्ति विशिष्ट अद्वितीय वैभवस्य सकल निगमसार सामरस्य निधानस्य भवशर्व पशुपति परमेश्वर महादेव रुद्र शंभो प्रभृति पर्यायवाचक शब्द सार प्रकाशित परम महिम विलासस्य स्वशेष भूत निखिल चैतन्य समुपासनानुगुण समुदित निज प्रसाद समर्पित पुरुषार्थ सार्धस्य परब्रह्मणः प्रतिपादकम् उपनिषत् शास्त्रं विचारणीयम्। तत्र उपनिषत् शास्त्रम् इति अत्र वैशिष्ट्यं वर्तते। तस्मात् यतो हि श्रवणविधेः किं भवति, अपूर्वविधिः, नियमविधिः, परिसंख्यानविधिः इत्यादीनि न भवन्ति, न सिद्ध्यन्ति। अत एव उक्तलक्षण युक्तस्य भगवतः परमेश्वरस्य एव उपनिषत् शास्त्र द्वारा विचारः संभवति। बहु आकरः शास्त्रार्थः वर्तते। वेदांत श्रवणं न पूर्वविधि गोचरः प्राप्तत्वात्। वेदांत श्रवणम् इति यद्यपि श्रवण विधि वाक्ये वेदांत ग्रहणं नास्ति, आत्मा वा हरे श्रोतव्य इति लिखितं, तत्र वेदांत वाक्यं तु नास्ति, वर्तते वा? यद्यपि श्रवण विधि वाक्ये वेदांत ग्रहणं नास्ति, तथापि आत्मा श्रोतव्य इति विधीयमानं ब्रह्मणि तात्पर्यावधारण रूपं श्रवणं ब्रह्मणो वेदान्तैक प्रमाणकत्वात् तत्तात्पर्यावधारण रूपं पर्यवस्यति इति भावः। श्रवणे विधिरेव न संभवति इति कुतस्तस्य प्रवर्तकत्वम् इति अभिप्रीत्य तत्र विधिय संभवे हेतुमाह नेति विधित्वेति। श्रवणे वेदांत श्रवणं साक्षात् विधीयत इति चेत विधित्व प्रयोजक रूप संपत्त्यभावात् तस्य विधित्व प्रयत
ये विधित्व प्रयोजक रूप या यत् संपत्तिर्भवति तस्य अत्र अभावः भवति। अतएव वेदांत श्रवणं साक्षात् न विधीयते इति न वक्तव्यम्। पुनः विधित्व विधित्वे प्रयोजकानि रूपाणि त्रैकालिका प्राप्ति पाक्षिक प्राप्ति समुचित प्राप्तयः यथा ये त्रैकालिक प्राप्ति ही त्रिकालेषु अनुष्ठेयं पाक्षिकं पक्षे पक्षे किं भवति दर्श पूर्णमासादीनि और पाक्षिक प्राप्ति समुचित प्राप्तयः व्रीहि प्रोक्षति इत्यत्र दार्शपूर्णमासिकेषु व्रीहिषु विधेयस्य प्रोक्षणस्य एतद्विध्यभावे कालत्रयेऽपि अन्यतः प्राप्तिर्न संभवति अतएव अतस्तत्र तत्प्राप्तिफलको अपूर्वविधिः। स्पष्टं भवति न वा? विधित्वं साक्षात् विधीयत इति निषिध्यते। तत्र निषेधे हेतुः विधित्व प्रयोजक रूप संपत्तेरभावः। तथा ही वेदांत श्रवणं न पूर्व विधिगोचरः। यदि विधित्व प्रयोजक रूप संपत्ति स्यात् वो अपूर्व विधिगोचरः और नित्य विधिगोचरः यद्वा परिसंख्यान विधिगोचरः येषु कश्चित् विधिः विधित्व प्रयोजक रूप संपत्तिः भवितुमर्हति तत् एकैकं कृत्वा निरस्यते। ये कालत्रयेऽपि अन्यतः प्राप्तिर्न भवति व्रीहीन् अवहन्ति इत्यत्र पुरोडाश प्रकृतिभूतानाम् एव व्रीहीणां पुरोडाश निरवर्तनार्थम् अपेक्षिते तण्डुली भावे लोकावगत साधनत्वेन एतद् विद्यभावेऽपि अवहननस्य आक्षेपतः प्राप्तिः संभवति। लोकावगत साधन तत्र उलूखलादि तत्र अवहननं भवति। लोक तत्र नखादिभिः अपि वितुषीकरणं शक्यते लोकावगत साधनत्वे। एतद् विध्यभावेऽपि हननस्य अपेक्षता आक्षेपतः प्राप्तिः संभवति। महाभूत विधि प्रयोजक रूप संपत्त्यभावः तस्य अभावेऽपि व्रीहीन् अवहन्ति इत्यादिवत् तत्रापि वेदांत श्रवणस्य विधानं स्यात्। किन्तु तत्र लोकावगत साधनत्वा विशेषात् कदाचित् नखविदलनादिकम् अपि प्राप्नुयात् इति पाक्षिक्य अवहननस्य प्राप्तिः। लोकावगत साधन ये उलूखल ग्राव इत्यादि अविशेषात् कदाचित् नखविदलनम् अपि प्राप्नुयात् इति पाक्षिकी अवहननस्य प्राप्ति। ततो अवहनने ततप्राप्तान् परिपूर्णफलो नियमविधिः। एतावता अपूर्वविधिगोचरत्वं निरस्तम्। तदनन्तरम् गोचरत्वं खण्डितम्। इदानीं किं भविष्यति? नित्यविधि अपूर्वविधेरनन्तरं भवति नित्यविधि लोपावत् वेदांत श्रवणं न च नियमविधि नित्यविधि नियमविधि नियमविधि गोचरत्वमपि नास्ति और परिसंख्यान विधि गोचरत्वमपि नास्ति। किन्तु तत्र लोकावगत साधनत्वा विशेषात् कदाचित् नखादिविदलनमपि प्राप्नुयात् इति अवहनने तदंश परिपूर्णफलो नियमविधिः। पाक्षिकी अवहनन प्राप्तिर्भवति तत्र नखदलनादि व्यावृत्य अवहन्ति इत्यस्मिन् हनधातुः वर्तते अवहननम्। अतो अवहनने तदप्राप्तांश परिपूर्णफलो नियमविधिः। अवहनने यत् अंशः न प्राप्यते
तस्य परिपूर्णार्थं नियमविधिर्भवति। इमामग्रिभ्णन् रशनयामृतस्य इति अग्निचयनप्रकरणाम्नातस्य मन्त्रस्य तत्र अनुष्ठेये ईश्वर ईश्वर अनुष्ठेये किं भवतां पाठे अनुष्ठेये अश्वरशनाग्रहणे अश्वरशना वल्गु इत्यस्य ग्रहणे रशनाग्रहणप्रकाशनसामर्थ्यरूपलिङ्गात् प्राप्तिः इमामग्रभ्यान्नशना रशनामृतस्य इति अश्वा अपि तदानीम् आदत्त इति विधिभावेऽपि सम्भवति एव। किन्तु लिङ्गाविशेषात् तत्रत्ये गर्धवरशनाग्रहणे प्राप्तिः स्यादिति तन्निवृत्त्यर्थं परिसंख्यानविधि अर्थात् गर्धवादिनि व्यावृत्य इमामग्रिभणन् रशनामृतस्य इति तत्र रशनायाग्रहणम् अश्वस्य एव भवति। तो परिसंख्यानविधिः अत्र स्यात्। यद्यपि परिसंख्या उदाहरणयोः पाक्षिकी नियता च वस्तुतो नास्त्येव। पशुविमुखेन कार्येण आक्षिप्ततया यवघातस्य पाक्षिकी प्राप्तिर्वक्तव्या। आक्षेपात् प्रागेव व्रीहि न अवहन्ति इति प्रत्यक्षशास्त्रं झटिति प्रवर्तते। तदनन्तरं प्रत्यक्षशास्त्रसिद्धेन एकेन उपायेन नैराकाङ्क्ष्यादि नियतोपायाक्षेप एव न प्रवर्तते। एवं प्रत्यक्षशास्त्रेण अश्वरशनाग्रहणे झटिति विनियुक्तस्य तेनैव नैराकाङ्क्ष्यात् रशनाद्वयसाधारण्येन लैङ्गिकविनियोगकल्पनं न प्रवर्तते। एवं च नियमपरिसंख्ययोर अपि अपूर्वविधिवत् वस्तुतो अप्राप्त एव विषयः वेदान्तश्रवणविधिः। श्रोतव्यः इति वाक्ये यत् वेदान्तश्रवणं तत्र आत्मा वा अरे श्रोतव्य इति वाक्यं वर्तते अत्र लिखितं। तथापि आत्मा श्रोतव्यः इति विधीयमानं ब्रह्मणि तात्पर्यावधारणं। वेदान्तश्रवणस्य विधानं अपूर्वविधिगोचरः अपि नास्ति और नियमविधिगोचरः अपि नास्ति, परिसंख्यानविधिगोचरः अपि नास्ति। तथापि नियमपरिसंख्याशास्त्रयोर अप्रवृत्ताओ अर्थाक्षेपेण नखविदलनस्यापि कदाचित् प्राप्त्या अवघातस्य पाक्षिकी एव प्राप्तिः स्यात्। मंत्रस्य च लिंग अविशेषेण गर्दवरशनाग्रहेणे विनियोगः स्यात्। तयो प्रवृत्तौ आक्षेपमन्त्रलिंगावतार प्रतिबन्धाद अवघातस्य नियततया मंत्रस्य गर्दभरशनातो निवृत्तिश्च लभ्यते इति नियमपरिसंख्या विधियोः प्रवृत्तौ अपूर्वविध्यविशेषे अपि आक्षेप मंत्र लिंगावतार प्रतिबन्धद्वारा अवघात नियमेन गर्दभरशनायां मंत्रवर्जनेन फलवत्वात् फलतो नियमपरिसंख्या व्यपदेशः इति अपूर्वविधिस्तयोर्भेदः। स्पष्टः भवति। यद्यपि नियमे तत्र पक्षतः प्राप्यते, यत्र किं भवति नियमविधिः इत्यस्मिन् पाक्षिकी अवहननस्य प्राप्तिर्भवति। तदंश प्राप्त्यर्थं फलो भवति नियमविधिः। यत् अंशतः यत् पाक्षिकी प्राप्तिर्भवति, पाक्षिकी प्राप्ति तस्य परिपूर्णार्थं भवति। पाक्षिकी अवहननस्य प्राप्तिः भवति, तस्य पूर्णार्थं भवति नियमविधि। नखविदलनेन नहीं, किन्तु श्रौतविहितेनैव उपायेन व्रीहीन् अवहन्ति। तद्वत् अश्वात् अनेन मन्त्रेण रशनाग्रहणं भवति। तत्र गर्धवस्य व्यावर्तनम् अपि अनेनैव भवति, परिसंख्यानविधिना, परिसंख्यानविधिना। तथापि अवघातशास्त्रेण अवघातनियमस्य
आक्षेपतो अवघात प्राप्य व्रीहांशेषु अवघात प्रापण रूपस्य रूपस्य अगरणे हम्म, उपायांतरेण साधारणेन आक्षेपेण आपातत उपायान्तरस्य निराकर्तुम् अशक्यतया तन्निवृत्तसम्भवेन नियमस्य प्रथमोपस्थितत्वात् विधेयकतत्वेन प्रत्यासन्नत्वाच्च प्राप्तांश परिपूर्णरूपो नियम एव फलम्। एव फलम् प्रत्यासन्नत्वात् च अप्राप्त्यंश परिपूर्ण रूप नियम एव फलम्। अत्र अप्राप्त्यंश रूपः नास्ति यस्य पूर्तिः स्यात् श्रोतव्य इति वाक्ये, अतएव अत्र नियमविधिः अपि न संगतम्। उपायान्तरनिवृत्तिश्च निवृत्तिश्च चरमोपस्थितत्वात् चरमोपस्थितत्वात् अविधेयकतत्वेन विप्रकृष्टत्वाच्च तद अनुनिष्पादनी न फलम्। परिसंख्योदाहरणे तु द्वयोरपि नित्यप्राप्तिसम्भवेन स्वरूपप्राप्तेः नियमस्य वा फलत्व अयोगात् इतरनिवृत्तिरेव फलम्। इतरनिवृत्तिरेव फलम्। एवं नियमपरिसंख्याविध्योः फलभेदे सति एवकारेण फलविवरणम् एकत्र अयोग व्यवच्छेद फलविवरणम् एकत्र अयोग व्यवच्छेदार्थम् अर्थम् अन्यत्र अन्ययोग व्यवच्छेदार्थम् इति विशेषः। नियम परिसंख्यान विध्योः फलभेदे एवकारेण एवकारः प्रवर्तते। एवकारेण फलविवरणम् एकत्र अयोग व्यवच्छेदार्थम् अन्यत्र परिसंख्यान पक्षे अन्वय अन्यत्र अन्ययोग व्यवच्छेदार्थम् इति विशेषः। एवं तत्र फलेषु अयोगं वर्तते अन्ययोगं वर्तते। फलविवरणम् एकत्र अर्थात् एकत्र नाम नियमविधि इति पक्षे, परिसंख्यानविधि पक्षे अन्ययोग व्यवच्छेदार्थम् इत्येव अत्र विशेषः। एवं अपूर्वविधित्वादि प्रयोजकरूपाणां मध्ये अन्यतमस्य सम्पत्त्यभावात् इत्यर्थः। अन्यरूपसम्बन्ध ननु अत्र वादी प्रत्यवस्थितः ननु प्राप्तत्वादिति हेतुः सिद्धः। ये यद् वक्ष्यमाणं वेदान्तश्रवणं नापूर्वविधिगोचरः कथं प्राप्तत्वात् पूर्वविधिगोचरत्वे अपूर्वविधिगोचरत्वे यत् अपूर्वविधिगोचरत्वे हेतुः प्राप्तत्वम् इति न सिद्धम्। प्राप्तत्वादिति हेतुरसिद्धः। प्राप्तत्वात् इति हेतुः असिद्धः। वेदान्तश्रवणकर्तव्यता बोध प्रमाण अनुपलम्भादित्यत आह प्राप्तिश्च इति। तो अत्र किं नाम प्राप्तिः इति आदौ ज्ञातव्यं। प्राप्तिश्च वेदान्तश्रवणं तदर्थावगतिसाधनत्वेन विधीयते इति हि प्रतीयते। तद् न सम्भवति। वेदान्तश्रवणं तदार्थावगतिसाधनत्वेन विधीयते इति हि प्रतीयते। तत् न सम्भवति। वेदान्तश्रवणं वेदांत सामान्य श्रवणमात्रं वेदान्तश्रवणं वेदान्तश्रवणं स्वविषय उपात्त अवगति साधनम् शास्त्रश्रवणत्वात् वैद्यशास्त्रश्रवणवत् इत्यादि।
इतः प्राप्तत्वं यत् प्राप्तत्वम् अत्र हेतुः प्राप्तत्वात् हेतुः अनेन आशंक्यते तन्न संभवति किं न प्राप्तिश्च अग्रे प्राप्तिः वक्ष्यमाण प्राप्तिः अपि सुसंगतं नास्ति सामान्यतः श्रवणमात्रं श्रवण विषय शब्दोपात्त अर्थावगति साधनम् इति नियमस्य वैद्यशास्त्र श्रवणादिषु दृष्टतया हेतुः अत्र आक्षिप्तः तदनन्तरम् उदाहरणं वैद्यशास्त्र श्रवणादिषु दृष्टतया तद्वद् वेदांत शास्त्र श्रवणेऽपि स्वविषय उपात्त अवगति साधनत्वस्य अनुमानेन प्राप्तेरित्यर्थः प्राप्तत्वात् यत् प्रोक्तम् तत्र प्राप्तिः किम् अग्रे उदाहरणेन वैदिकशास्त्र इत्यादिवत् वैद्यशास्त्र श्रवणादि वत् तत्र प्राप्तिः एवं उदाहरणं दीयते स्यादेतत् वेदांत श्रवणस्य अर्थावगति साधनत्वेन विधेः प्रतीतौ खलु तत्प्राप्तेः समर्थनेन तत्र विधिर् निरसनीयः तत्प्रतीतिरेव कुतः यदि वेदांत श्रवणस्य अर्थावगति साधनत्वेन विधेः प्रतीतौ यदि विधिः तत्र वेदांत श्रवणं यत् उच्यते विषयोपात्त तद्विषयोपात्त तद्विषयः वेदांत श्रवणस्य यः विषयः आत्मा ब्रह्म वा तद्विषयोपात्त अवगति साधनं यत् तद्विषयोपात्त अवगति साधनं शास्त्र श्रवणत्वात् भवति तत्र विधेः इत्यस्य तत्र औचित्यं नास्ति स्यादेतद् वेदांत श्रवणस्य अर्थावगति साधनत्वेन विधेः प्रतीतौ खलु तत्प्राप्तेः समर्थनेन तत्र विधि निरसनीयः प्रतीतिरेव कुतः विधेः तत्र प्रतीतिरेव न भवति न खलु आत्मा श्रोतव्य इत्यत्र अवगतिकामेन इति विशेषणम् अस्ति प्रकरणात् लभ्यत इति चेत् न प्रकरणात् लभ्यत इति चेत् तत्र प्रकरणात् इति अपि वर्तते प्रकरणेन अत्र यस्य वेदांत श्रवण इत्यादीनां प्रकरणं भवति प्राप्तत्वात् तद्विधिः प्राप्तम् इति न वक्तव्यं यतोहि तत्र प्रतीतिरेव नास्ति तत्र विधिरेव नास्ति वादिः आशंकते न खलु आत्मा श्रोतव्य इत्यादि इत्यत्र अवगतिकामेन इति विशेषणम् अस्ति आत्मा श्रोतव्यः मन्तव्यो निदिध्यासितव्यः अत्र अवगतिकामेन इति विशेषणं नास्ति प्रकरणात् लभ्यत इति चेत् न तत्र अवगतिकामः अत्र विशेषणं नास्ति प्रकरणात् अत्र आत्मनः श्रोतव्य मन्तव्य निदिध्यासितव्य इत्यादि प्रकरणे तत्र स्वयमेव प्राप्यते तत्र अवगतिकामे तत्र येनाहं नामृतास्यां किमहं तेन कुर्यां यदेव भगवान् वेद तदेव ब्रूहीत् इति उपक्रमगत मैत्रेयी प्रश्नस्य अमृतत्व साधन विषयतया प्रकरण आलोचनायाम् अमृतत्वस्य एव फलत्वेन अन्वयलाभात् अमृतत्वस्य एव फलत्वेन अन्वयलाभात् तत्फलकत्वे च अपूर्व विधित्वस्य प्रत्याख्यातुम् अशक्यत्वात् तो यदि अत्र अमृतत्वं यदि फलं भवति तर्हि अस्य विधित्वं प्रत्याख्यातुं न शक्यते अपूर्वविधित्वं प्रत्याख्यातुं न शक्यते ननु श्रवणविधिसन्निधौ द्रष्टव्य इति अनुवादः तस्यैव फलसमर्पकः श्रवणविधिः सन्निधौ श्रवणविधिः इत्यस्मिन् आत्मा वा अरे द्रष्टव्यः इति तत्र वर्तते एकस्मिन् एव वाक्ये वर्तते द्रष्टव्य इति अनुवादः तस्यैव फलसमर्पकः अतस्तत्र दृशि धातुना ज्ञानमात्रं विवक्षितम् इति वक्तव्यम् आत्मनः दृश्यत्वं तु न भवति कस्यापि मते अत्र दृशि धातोः ज्ञानमात्रं विवक्षितम् इति वक्तव्यं साक्षात्कारस्य शब्दप्रमाणत्वा योगादिति चेत् न
साक्षात्कारस्य शब्दप्रमाणफलत्वायोगात् इति चेत् न साक्षात्कारस्य साक्षात् तत्फलत्वासंभवेऽपि श्रवणजन्यवेदान्तार्थनिर्णय सापेक्ष निधिध्यासनसाध्यस्य तस्य तद्द्वारा परंपरया तत्फलत्वसंभवात्। तत्र श्रवण यदि साक्षात्कारः दृशि धातुः ज्ञानमात्रं यद् विवक्षितं तत्र साक्षात्कारः अर्थात् ज्ञानं साक्षात्कारस्य शब्दप्रमाणफलत्वायोगात् इति चेत् न साक्षात्कारः शब्दप्रमाणफलस्य शब्दप्रमाणस्य फलं न भविष्यति तन्न न भवति यतोहि साक्षात्कारस्य साक्षात् फलत्वासंभवेऽपि साक्षात्कारस्य साक्षात् फलं न संभवति। तथापि श्रवणजन्यवेदान्तार्थनिर्णय सापेक्ष निधिध्यासनसाध्यस्य तस्य द्वारा परंपरया इति साक्षात्कारः अर्थात् ये आत्मा वा अरे द्रष्टव्यः द्रष्टव्या ही नाम ज्ञानं तस्य साक्षात्कार इति पर्यायः। साक्षात्कारः साक्षात् शब्दप्रमाणस्य फलं न भवति तथापि साक्षात् तत्फलत्वस्य संभवेऽपि श्रवणजन्यवेदान्तार्थ तात्पर्य सापेक्ष निधिध्यासनसाध्यस्य तद्द्वारा दृष्टव्यः श्रोतव्यो मंतव्यो निधिध्यासितव्यः तत्र परंपरया तत्फलत्व संभवात्। फलत्वम् अत्र अमृतत्वम् येनाहं नामृतास्यां किं तेन ये पुरा यत् प्रोक्तं ये उपक्रमे अस्य फलं सम्पूर्णस्य प्रकरणस्य फलम् अमृतत्वम् एव प्रोक्तं तत्फलत्वा संभवात् तत्फलत्व संभवात् परंपरया भवति साक्षात् नापि स्यात्। ननु वेदांत श्रवणजन्यर्थ ज्ञानस्य निधिध्यासनानुष्ठानस्य अनुष्ठान एव अपेक्षणीयत्वात् कर्मानुष्ठानोपयोगी अर्थज्ञानस्य कर्मफले स्वर्गादावेव निधिध्यासनकाले साक्षात्कारे कारणत्वं नास्ति कारणभूतस्य वेदांत श्रवणस्य सुतरां तत्र कारणत्वं न संभवति। पूर्व पक्षः पुनः वेदांत श्रवणस्य वेदांत श्रवणजन्य अर्थज्ञानस्य निधिध्यासन अनुष्ठान एव अपेक्षणीयात् एव उपक्षीणत्वात् अपेक्षणीय एव उपक्षीणत्वात्। यदि वेदांत श्रवणजन्य अर्थज्ञानं भवति निधिध्यानस्य एव उपक्षीणत्वात् तत्र निधिध्यानस्य एव आवश्यकता न भवति। एवं कर्मानुष्ठानोपयोगी अर्थज्ञानस्य कर्मफले स्वर्गादाविव यथा कर्मानुष्ठानोपयोगी अर्थज्ञानं भवति तस्य फलं भवति स्वर्गः तद्वत् निधिध्यासनफलस्य साक्षात्कारे कारणत्वं न भवति तस्यापि कारणभूतस्य वेदान्तश्रवणस्य सुतरां तत्र कारणत्वं न भवति। अतएव वेदान्तश्रवणस्यापि तत्र कारणत्वं न भविष्यति। दृष्टव्यः इत्यस्य श्रोतव्यः अस्य पूर्वं यः श्रोतव्यः भवति तद् दृष्टव्यः इति पदस्य अर्थः साक्षात्कारः यद्वा अत्र दृशि धातु ज्ञानार्थं स्वीकृतम्। दृष्टान्ते कारणताग्रह प्रमाणाभावात् तथैव इह तु दृष्टव्य श्रोतव्य इति तद् ग्राहक प्रमाणसत्त्वे कथं कारणत्वं न स्यात् न च कारणेन अनर्थनिर्णये न व्यवधानं बाधकम्। दृष्टव्य श्रोतव्यः इति तद् ग्राहक प्रमाणसत्त्वे ग्राहक प्रमाणसत्त्वं किं श्रवणविधेः मुख्ये पुरुषार्थे फले समर्पकत्वं कारणभूतस्य वेदान्तश्रवणस्य तत्र कारणत्वं न संभवति। तो तद्ग्राहक प्रमाणसत्त्वे कथं कारणत्वं न स्यात् तत्र प्रसंगे माभिभूति यतु द्रष्टव्य श्रोतव्य इति तद्ग्राहक प्रमाणसत्त्वे कथं कारणत्वं न स्यात् न च कारणेन न च अकारणेन अर्थनिर्णये न व्यवधानं बाधकम्। कारणत्वम् अस्ति कारणत्वं च वर्तते
और कारणत्वाभावे अर्थनिर्णये व्यवधानं बाधकत्वं नास्ति। चाक्षुष साक्षात्कारे चाक्षुष संयोग जनक कर्मणो अकारणत्वेऽपि सन्निकर्षद्वारा चक्षुषः कारणत्वदर्शनेन कारणव्यवधानस्य तद्बाधकत्वाभावात् चाक्षुष साक्षात्कारः द्रष्टव्यः इति चाक्षुष साक्षात्कारे चाक्षुष संयोग जनक कर्मणो अकारणत्वेऽपि चाक्षुष संयोगजनक अकारणत्वं भवति। चक्षु इंद्रिय विषय सन्निकर्षः अत्र न भवति। तर्हि चक्षु द्रष्टव्यः इति पद दृशि धातुः ज्ञानार्थं स्वीकृतम्। चक्षुषा कारणत्व दर्शनेन अकारण व्यवधानस्य तद्बाधकत्वाभावात् तस्य बाधकत्वं नास्ति। तद्बाधकत्वेव बाधकत्वेव श्रुतश्रवणकारणत्वोपपत्त्यर्थं तज्जन्यस्य अर्थज्ञानस्यापि निधिध्यासनद्वारा साक्षात्कारकारणत्वोपपत्तेश्च। तो श्रुतश्रवणकारणत्व उपपत्त्यर्थं तत्र तज्जन्यस्य अर्थज्ञानस्यापि निधिध्यासनद्वारा साक्षात्कारणत्वं सिद्ध्यति। यद्वादिना पुरा प्रोक्तं तत्र कारणतायां प्रमाणाभावः। और किं प्रोक्तं वेदांत न तु निधिध्यासनफले साक्षात्कारे कारणत्वं न तु तस्य निधिध्यासनस्य अपि कारणभूतं कस्य वेदान्तश्रवणस्य अपि तत्र कारणत्वं न सिद्ध्यति। तरां तस्यापि कारणत्वं तो कथं कारणत्वं न स्यात् अर्थात् भवति एव। और तत्र बाधकत्वे सति अपि कारणत्वं न बाध्यते, अबाधकत्वे सति अपि उभयोः कारणत्वे बाधा न आयाति। ननु पुनः शंका क्रियते ज्ञानप्रसादेन विशुद्धसत्त्वः ततस्तु पश्यते निष्कलं ध्यायमानम् इति श्रुत्यन्तरे साक्षात्कारस्य निधिध्यासनफलत्वावगमात् इह सन्निहितश्रवणफल समर्पकस्य दृष्टव्यपदस्य तदन्यज्ञानपरत्वं वक्तव्यम् इति चेत् दृष्टव्यपदस्य ज्ञानप्रसादेन विशुद्धसत्त्वः ततस्तु तं पश्यते निष्कलं ध्यायमानम्। अत्र पश्यः यद्वर्तते ततस्तु तं पश्यते इति श्रुत्यन्तरे साक्षात्कारस्य निधिध्यासन फलत्वावगमात् यः सन्निहित श्रवण फलसमर्पकस्य दृष्टव्यपदस्य तदन्यज्ञानपरत्वं वक्तव्यम् इति चेत् न अन्यज्ञानपरत्वफलं नास्ति। दृष्टव्यः इति अत्र श्रवण निरवर्त्य निधिध्यासनजन्ये साक्षात्कारे श्रवणस्यापि श्रुतिबलात् कारणत्वोक्तेः। श्रुतिबलात् निधिध्यासनजन्ये साक्षात्कारे श्रवणस्यापि परम्परया कारणत्वम् अस्ति एव। कथम् अस्ति तस्य उदाहरणं कारणत्वोपपत्तेः। पुरोडाश निर्वर्त्ये यागे पुरोडाशः निर्वर्त्ये यागे पुरोडाश निर्वर्तकानां व्रीहीणां यजेत इति श्रुतिबलेनैव कारणत्वोपगमात् यथा पुरोडाश यस्मिन् यागे पुरोडाशः निर्वर्त्यते तस्मिन् पुरोडाश निर्वर्तकानां व्रीहीणामपि व्रीहिभिर्यजेत इति श्रुतिबलम्। तेन श्रुतिबलेन कारणत्वाभ्युपगमात् पुरोडाश निवर्तकानां व्रीहीणामपि व्रीहिभिर्यजेत् इति व्रीहिभिर्यजेत् इति श्रुतिबलेन शास्त्रो अत्र मन्त्रबलेन कारणत्वाभ्युपगमात् तत्र कारणत्वं भवति। सामशब्दोक्तगीत्यभिव्यक्त ऋक्सानिधानरूपे स्तोत्रे साम्ना स्तुवीत इति श्रुतिबलात् साम्नोऽपि कारणत्वाभ्युपगमात्। सामशब्देन शब्दोक्त गीति अभिव्यक्त ऋक्सादि गुणाविधान रूपे स्तोत्रे
साम्ना स्तुवीत इति श्रुतिबलात् साम्नोऽपि कारणत्वाभ्योगमात् स्तवने स्तवने ये गीतिना साम इति यत् प्रसिद्धं सामशब्दोक्त गीति अभिव्यक्त ऋक्साध्ये ऋक्साध्ये उद्गीत ऋजध्यूढः साम गीयते तत्र वर्तते बृहदारण्यके गुणाविधान रूपे स्तोत्रे साम्नास्तुवीत इति श्रुतिबलेन साम्नः साम्नोऽपि कारणत्वाभ्योगः साम्नः अपि तत्र कारणत्वं सिद्ध्यति अत्र उदाहरणे आक्षेपः क्रियते ननु दृष्टव्यपदेन श्रवणविधिवाक्य बहिर्भूतेन श्रवणस्य अवगति साधनत्वेन विधिप्रतीतिरमाभूत् तदन्तरभूतेन तव्यप्रत्ययेनैव सा लभ्यते नहि वेदान्तश्रवणं प्रति अपि आत्मनो विषयत्वरूपं कर्मत्वं प्रतीयते दृष्टव्यपदेन ये श्रवणविधिवाक्यभूतेन श्रवणस्य अवगति साधनेन विधि प्रतीतिः मा भूत् श्रवणस्य अवगति बहिर्भूतेन श्रवण विधिवाक्य बहिर्भूतेन श्रवणस्य अवगति साधनत्वेन विधि प्रतीतिरमाभूत् तदन्तरभूतेन तव्यप्रत्ययेन श्रोतव्यः इत्यत्र तव्यप्रत्ययेन सा लभ्यते तव्यप्रत्ययेन सा विधिः लभ्यते सा विधिः लभ्यते तव्यः तव्य इत्यनेन विधिः लभ्यते नहि वेदांत तेन हि वेदांत श्रवणं प्रति अपि प्रत्यपि आत्मनो विषय कर्मत्वं प्रतीयते यत्र कोष्टके ते लभ्यते नहि वेदांत श्रवणं प्रति अपि आत्मनो विश्वत्वरूपत्वं कर्मत्वं प्रतीयते आत्मनः विषयरूपत्वं कर्मत्वं वा न प्रतीयते विषय रूपत्वम और नहीं वेदांत देखो एकेन ये पाण्डुलिपि भेदेन ते इति तृतीये इदं न पाठ एव दृश्यते एकस्मिन् पाण्डुलिप्यां ते इति नास्ति सा लभ्यते तव्यप्रत्ययेनैव सा लभ्यते नहि वेदांत श्रवणं प्रति आत्मनो विषयत्वरूपं कर्मत्वं प्रतीयते तत्र तेन हि वेदांत श्रवणं प्रति आत्मनो विषयरूपं कर्मत्वं प्रतीयते ये दो यदि एकत्ता ते इति स्वीक्रियते तो संपूर्णं वाक्यं विपरीतं भवति अर्थः भिन्नं भवति ते इति उपेक्षा नहि भवतां पुस्तके किं वर्तते नहि लभ्यते भी वर्तते लभ्यते कोष्ठे ते इति वर्तते ते इति उपेक्षा यतोहि केवलम् एकस्मिन् पाण्डुलिप्यां पञ्चसु एकस्यामेव पाण्डुलिप्यां ते इति वर्तते अतः ते अस्माभिः न स्वीकृतं नहि वेदांत श्रवणं प्रति अपि आत्मनो विषयरूपं कर्मत्वं प्रतीयते यस्य स्पष्टः भवति आत्मा वारे द्रष्टव्यः श्रोतव्यो मन्तव्यो निदिध्यासितव्यः तत्र वेदांत श्रवणं प्रति आत्मनः विषयरूपत्वं कर्मत्वं न प्रतीयते निषिध्यते न च आत्मा वेदांत श्रवणस्य साक्षात् विषयो भवति अच्छा अत्र उभयथा खण्डनं क्रियते तेन हि वेदांत श्रवणं यतो हि तव्य प्रत्ययेनैव सा लभ्यते तो तेन हि वेदांत श्रवणं प्रति अपि आत्मनो विषयत्वरूपं कर्मत्वं प्रतीयते तो अत्र न चात्मा इति अग्रिमं वाक्यं विसङ्गतं न च आत्मा वेदांत शब्दश्रवणस्य साक्षात् विषयो भवति भवति तु प्रत्यक्ष प्रमाण विषयो घटः आत्मा वेदांत श्रवण विषयस्य साक्षात् विषयः न भवति
भवति तु यथा प्रत्यक्षप्रमाणविषयः घटः भवति, अनुमानप्रमाणविषयो वह्निः पूर्वादिलिङ्गेभ्यः घटवह्निवत्, तत् साध्यावगतिविषयतया व्यवहितविषयः, तथा च तथा भूतं व्यवहितविषयत्वम् एवात्र तव्यप्रत्ययेन बोध्यत इति उपादनीयम्। विहितविषयत्वम् एवात्र तव्यप्रत्ययेन बोध्यत उपादनीयम्। एवं च तत्समानसंवित् संविद्यत या आत्मविषयावगति साधनत्वमपि श्रवणस्य प्रतीयत इति तेन रूपेण श्रवणेन विधिरुपपद्यत इति चेत् एवं च तत्समान संवित्, अच्छा ये बोध्यता इति पूर्वपक्षः। आत्मविषयावगति साधनत्वमपि श्रवणस्य प्रतीयत इति तेन रूपेण श्रवणे विधिरुपपद्यत इति चेत् स्यादेतदेवं यदि वेदान्त शब्दमात्रगोचर ज्ञानं यः श्रवणं भवेत्। यदि वेदांत शब्दमात्र गोचर ज्ञानं श्रवणं भवति तर्हि भवतां मतं समीचीनम्। श्रवणस्य तेन रूपेण श्रवणे विधिरुपपद्यत इति चेत् किं तु वेदान्तानां ब्रह्मणि तात्पर्यावधारणम् अत्र श्रवणं विवक्षणीयम्। श्रवणं वेदान्तानां ब्रह्मणि तात्पर्य अवधारणम् अत्र श्रवणं विवक्षणीयम्। विवक्षति। श्रवणं हि नाम श्रुतिषडलिङ्गद्वारा समस्त समेषां वेदान्तानां ब्रह्मणि उत्तमविपक्षे ब्रह्मात्मेक्ये परमं तात्पर्यं भवति इति निश्चयदार्ढ्यं भवति श्रवणं। किन्तु वेदान्तानां ब्रह्मणि तात्पर्यावधारणम् अत्र श्रवणं विवक्षणीयं। तथैव भाष्यकृता समन्वयसूत्रे श्रवणं नाम सर्वेषां वेदान्तानां परात्परे उपक्रमादिभिर्लिङ्गैः शिवे तात्पर्यनिर्णयः। अत्र शिवः श्रीकण्ठभाष्ये शिवः एव ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मपर्यायत्वेन सर्वत्र शिव एव उल्लिखितमस्ति इति विरुद्ध प्रसिद्धिमुदाहृत्य वक्ष्यमाणत्वेन तत्रैवावगति साध्यत्वेन विधिशङ्कायाः प्राप्तिसमर्थेन तन्निरासस्य कर्तव्यत्वात् न च तात्पर्यावधारणस्य आत्मा विषयो न भवति। तात्पर्यावधारणस्य आत्मा विषयो न भवति अर्थात् भवत्येव। येन तत् साध्यावगतिविषयत्वलक्षणं व्यवहति विषयत्वं तव्यप्रत्ययार्थ इति आश्रीयेत। येन विषयत्वाभावे साध्य अवगति विषयत्वलक्षणं व्यवहित विषयत्वं तव्यप्रत्ययार्थ इति आश्रीयेत। अस्ति हि ब्रह्मणि तात्पर्यावधारणे ब्रह्मणोऽपि विषयत्वम्। अतो वेदांत तात्पर्यावधारणस्य आत्मा विषयी कर्तव्य इति अर्थाश्रवणे अर्थाश्रयणे नास्ति अनुपत्तिः इति न व्यवहित विषयत्व अर्थाश्रयेण आत्मावगति साधनत्वस्य प्रतीतिः उपपादयितुं शक्या। एवं तर्हि अग्रे पठ्यताम्। एवं तर्हि ग्रहणस्यावगति साधनत्व प्रतीतिः अर्थस्वभावेनैवास्तु व्रीहीन् अवहन्ति इत्यत्र वहनस्य अवहनस्य साधनत्व प्रतीतिः इवेति चेन्न तथा सति लोकसिद्धकार्यकारणभाव लोचनैव अर्थावगतेः फलत्वेन प्राप्तिं समुपगम्य तत्फलक श्रवणविधिरिति शङ्कावतरणे प्राप्तविषये विधिरुन्मज्जन्नियम विधित्वादि रूपेणैव उन्मज्जतीति तत्र अपूर्वविधित्वशङ्का अवकाशाभाव प्रसंगात् अपूर्वविधित्वे या शंका भवति तस्य शंकायाः अभावप्रसंगः अत्र प्रसज्येत।
यतोहि शङ्कावतरणे प्राप्तविषये विधिः उन्मज्जत् नियमविधित्वादिरूपेण एव उन्मज्जति। यत्तव्य इति श्रवणविधिः श्रोतव्यः। तस्माद् अवगतिसाधनत्वेन अपूर्वविधिरिति शङ्का निराकरणार्थम् अनुमानी प्राप्तिप्रदर्शनम् इदम् अकाण्डताण्डवम् इति चेदुच्यते। तो अवगतिसाधनत्वेन अपूर्वविधिरिति शङ्का निराकरणार्थम् अवगतिसाधनत्वेन अपूर्वविधिः इत्यस्मिन् या शङ्का उदयति तेषां निराकरणार्थम् अनुमानेन प्राप्तिप्रदर्शनम् इदम् अकाण्डताण्डवम् इति चेत् उच्यते। यदि अवगतिसाधनत्वेन अपूर्वविधिः इति शङ्काया निराकरणार्थम् अनुमानेन प्राप्तिप्रदर्शनं स्यात् चेत् तत् यत् भवता अकाण्डताण्डवम् अत्र उपस्थापितम् इति चेत् वादिना यदि वादी एवम् आशङ्कते तर्हि उच्यते श्रोतव्य इत्यत्र श्रवणे विधिप्रतीत्या तस्य फलाकाङ्क्षायां सन्निहितं द्रष्टव्यफलं फलसमर्पकं युक्तम्। अपूर्वविधिः कथं नास्ति इत्यस्य अस्य समर्थने युक्तिः दीयते। श्रोतव्य इति अत्र श्रवणे विधिप्रतीत्या तस्य फलाकाङ्क्षायां श्रवणस्य फलाकाङ्क्षायां सन्निहितं यद् द्रष्टव्यफलं भवति तस्य द्रष्टव्यपदं फलसमर्पकं युक्तम्। तत्र दृशिधात्वर्थ साक्षात्कारस्य कारः तस्य साक्षात् फलं भवितुं नार्हति। दृशिधातोः साक्षात्काररूपे दृष्टिदात्मा वा अरे द्रष्टव्यः तत्र श्रवणे तस्य साक्षात् फलं भवितुं नार्हति। क्वचिदपि शब्दप्रमाणतः साक्षात्कार अदर्शनेन शब्दप्रमाणमात्रस्य तं प्रति अयोग्यत्वावधारणात् तत्फलकस्य निधिध्यासनविधेः सत्त्वात् निधिध्यासनद्वारा तस्य फलत्वसम्भवेऽपि तत्फलकत्वबोधश्रवणविधेर्नास्ति प्रयोजनम्। तद्धि न तावत् निधिध्यासनं प्रवृत्त्यर्थम्। निधिध्यासने अपि यत्र विधेः श्रूयमाणतया तस्य ततस्थितं पश्यत इति श्रुत्यन्तारानुसारात् ततस्तुतं पश्यते निष्कलं ध्यायमानम् ये श्रुतिः वर्तते। अत्र तं पश्यते निष्कलं ध्यायमानम् इति श्रुतिः तत्र निधिध्यासनफलत्वा अवगमात् तत्र ये विषयत्वम् अत्र मन्ये विषयत्वं स्वीकृतम्। आत्मनः कर्मत्वं विषयत्वं स्वीकृतम्। दृशिधातोः विषयत्वं सिद्धान्ते तु दृशिधातोः दृशिधातोः अत्र केवलं ज्ञानार्थं ज्ञातव्यः। नापि श्रवणस्य ततस्तुतं पश्यते इति श्रुत्यन्तरानुसारात् साक्षात्कारफलत्वेन तदर्थिनस्तत्र स्वविधित एव प्रवृत्त्युपपत्तेः। नापि श्रवणे प्रवृत्त्यर्थं श्रवणस्य तस्य निधिध्यासनविधेः श्रवणे प्रवृत्त्यर्थं न भवतु प्रवृत्त्यर्थं नास्ति। श्रवणस्य परम्परया निधिध्यासनसाध्य साक्षात्कारजनकत्वज्ञानेऽपि परम्परा घटकार्थावगतिजनकत्व अज्ञानेन तदर्थितया तत्र प्रवृत्तेरनुपपत्तेः। अन्यतः तज्जनकत्वज्ञाने ततएव च प्रवृत्त्युपपत्तेः व्रीहि सामादि न्यायेन एतद् विधिसामर्थ्यादेव श्रवणस्य पार्ष्टिकान्वय कल्पनया श्रवणे प्रवृत्तिरुपपद्यते न। अत्र कश्चित् न्यायः भवति व्रीहि सामादि न्यायः तेन विधिसामर्थ्यात् श्रवणस्य पार्ष्टिकान्वय यत् पृष्ठे भवति तस्य पूर्वम् अन्वयः कृते सति पार्ष्टिकान्वयकल्पनया श्रवणे प्रवृत्तिः उत्पद्यते।
निदिध्यासनस्य तन्न तत्कल्पनस्य वस्तुसामर्थ्यावगति अधीनत्वात्। पार्ष्टिकान्वयकल्पनायाः वस्तुसामर्थ्यावगति अधीनत्वात्। इह च बहुशः कृतश्रवणानामपि प्रायशस्तत्त्वनिर्णयादर्शनेन अकृतश्रवणस्यापि गर्भस्थस्य वामदेवस्य तद्दर्शनेन च उभयतः तद्व्यभिचारेण वस्तुसामर्थ्या सिद्धेः। तत्कल्पनाया पार्ष्टिकान्वयकल्पनया तत्र वस्तुगत्याधीनं भवति। सामर्थ्य अवगत्यधीनत्वं पार्ष्टिकान्वयकल्पनाया गर्भस्थ एव वामदेवः तद्दर्शनेन च उभयतस्तद्व्यभिचारेण वस्तुसामर्थ्या सिद्धेः। गर्भे सन् वामदेवः किं वर्तते, अहं मनुरभवन्नहं वामदेवः गर्भ एव सन् प्रतिपेदिरे श्रुतिवाक्यं वर्तते। प्रायशः तु तत्र श्रवणमन्तरे प्रायशः तद् निर्णयादर्शनेन कृतश्रवणस्य अपि तद् निर्णयः बहुनां न भवति। पदद्वयोः ज्ञानं यावत् न भवति, यद्वा यावत् दृढनिश्चयम् एव तावत् अशेषवेदान्तानां ब्रह्मणि शिवे परमशिवे एव तात्पर्यं भवति इति निश्चयदार्ढ्यम् एव तत्र श्रवणं भवति। उक्तं ब्रह्मणि तात्पर्यावधारणम् अत्र श्रवणं विवक्षणीयम्। यदि वेदान्त शब्दमात्रगोचरज्ञानसिद्धं श्रवणं स्यात् तर्हि वादिनां सुसङ्गतं स्यात्। तत्र ननु वामदेवस्य निदिध्यासनं विना साक्षात्कारो दृष्टा इति निदिध्यासनस्यैव व्यतिरेकव्यभिचारः न श्रवणस्य इति चेत् न। उदरवादी कथयति यत् वामदेवेन प्रतिपेदिरे, प्रतिपेदिरे इत्यस्य नाम दृष्टवान्, दृष्टव्यः इति तस्य साक्षात्कारः जातः वामदेवस्य। साक्षात्कारानन्तरं तत्र श्रवणैरपेक्षेण श्रवणं विना एव तस्य साक्षात्कारः जातः। साक्षात्कारस्य निदिध्यासनं विना साक्षात्कारः दृष्टः। वादी अत्र आशङ्कते निदिध्यासनस्य एव व्यतिरेकव्यभिचारः निदिध्यासनस्य। निदिध्यासनं विनापि वामदेवः गर्भासन्नेव प्रतिपेदिरे। न श्रवणस्य अत्र व्यतिरेकव्यभिचारः नास्ति। तत् न कथं नहि गर्भे साक्षात्कारवतो वामदेवस्य गर्भ एव निदिध्यासनस्य तदनुष्ठानोपयोगी योगी अर्थावगतेरपि कल्पयितुं शक्यत्वेन गुरुमुखाधि गर्भे साक्षात्कारवतः वामदेवस्य गर्भ एव निदिध्यासनस्य तदनुष्ठानोपयोगी अर्थावगते अर्थात् श्रवणादीनाम् अध्ययनश्रवणादीनाम् अवगतेरपि कल्पयितुं शक्यत्वेन गुरुमुखद अधीन न्यायविचारलब्धतात्पर्य निर्णयात्मके अर्धावगतिकारणे श्रवण एव व्यभिचार पर्यवसानात्। तो यदि निदिध्यासनस्य व्यतिरेकव्यभिचारः अत्र अभिप्रेतं सिद्ध्यति न तु श्रवणस्य इति चेत् तत्र श्रवणस्य अर्थावगतेः अपि कल्पयितुं शक्यः। अर्थावगते वामदेवस्य गर्भे निदिध्यासनस्य निदिध्यासनस्य अनुष्ठानोपयोगी अर्थावगतेरपि कल्पयितुं शक्यत्वेन तत्र अर्थावगति उपयोगी यत् अक्षरग्रहणं आसीत् तच्च वामदेवस्य गर्भ एव आसीत्। वनपर्वे आख्यायिका वर्तते। महाभारतस्य वनपर्वे आख्यायिका वर्तते यत् वामदेवः कहोलः छात्रान् विस्वरं पाठयति स्म। स गर्भः सन् एव गर्भस्थः एव वामदेवः पितरम् आक्षिप्य वह शुद्धं पाठ्यते एवं सिद्ध्यति। तत्र व्यतिरेकव्यभिचारः
निधिध्यानस्य नास्ति, श्रवणस्य अपि नास्ति और अक्षरग्रहणस्य अपि नास्ति। ये गर्भ एव तदनुष्ठानोऽपि योगी अर्थावगतेरिव कल्पयितुं शक्यत्वेन गुरुमुखाधीन न्याय विचार लब्ध तात्पर्य निर्णयात्मके अर्थावगति कारणे श्रवण एव व्यभिचार पर्यवसानात्। तस्मात् द्रष्टव्य इत्यत्र दृशि धातोः चाक्षुष साक्षात्कारवाचकस्य मनस साक्षात्कारेऽपि लक्षणायाः कल्पनीयत्वात्। दृशत्र दृश्य शब्दः दृशि धातोः चाक्षुष साक्षात्कारवाचकः भवति, तथापि अत्र दृशि धातुः अत्र प्रकरणात् प्रसंगात् ज्ञाने ज्ञान अर्थे स्वीकृतम्। ज्ञानं मानस साक्षात्कारे लक्षणायाः कल्पनीयत्वात् तं विहाय स्वसन्निहित श्रवण विधि आकांक्षानुसारेण अवगति सामान्ये लक्षणाकल्पनं युक्तम्। तथा च आगममूले अर्थे पुत्रेष्टिकारीर्यादि न्यायेन पुत्रेष्टिकारी न भवन्ति भवता पुत्रेष्टिकारीर्यादि न्यायेन वयदो व्यभिचारदर्शनं न दोष इति व्यभिचारदर्शने सति अपूर्वविधिरभ्युपगन्तुं शक्यः। एवं अपूर्वविद्याशंकायां न्यायेन पुत्रेष्टिकारीर्यादि न्यायेन इति तत्र वर्तते। पुत्रेष्टिकारीर्यादि न्यायेन उभयतो व्यभिचारदर्शनं न दोष इति व्यभिचारदर्शने सति अपि अपूर्वविधिरभ्युपगन्तुं शक्यः। तत्र व्यभिचारदर्शनं न दोष व्यभिचारदर्शने सति अपि अपूर्वविधि अत्र कल्पयितुं शक्यः। क्व तत्र श्रवणविधि इत्यस्मिन्। एवं अपूर्वविद्याशंकायां सत्याम् अनुमानेन प्राप्तिसमर्थनं संगच्छत एव। तत्र अपूर्वविधिः यत्र भवति, आकांक्षायां यत्र पूर्वविधिः भवति तत्र अनुमानेन प्राप्तिसमर्थनं सुसंगतम्। ननु अस्तु एतदेवं तथापि अनुमानम् अनुपपन्नम्। तत्र अनुमानम् अत्र अस्वीकृतं। तथा हि अत्र वेदान्तश्रवणमात्र गोचरज्ञानं पक्षः उत तात्पर्याय धारणम्। अत्र वेदान्तशब्दमात्रगोचरं ज्ञानं पक्षः अस्मिन् वेदान्तशब्दमात्रगोचरज्ञानं पक्षः उत तत्तात्पर्य अवधारणं नाद्यः। वेदान्तश्रवणमात्रगोचरज्ञानं अत्र पक्षः नास्ति। तत्र अर्थावगतिसाधनत्वस्य अनुमानः प्राप्तौ अपि श्रोतव्य इति श्रवणशब्दार्थत्वेन अभिमते तात्पर्यावधारणे तदप्राप्त्या तद्विधिनिरासः सिद्धिप्रसङ्गात्। श्रोतव्य इत्यत्र श्रवणशब्दार्थत्वेन अभिमते तात्पर्यावधारणे तदप्राप्त्या वेदान्तशब्दमात्रगोचरज्ञानम् अत्र नाभिप्रेतं, यतो हि तात्पर्यावधारणं मुख्यपक्षः। प्राप्तावपि श्रोतव्य इत्यत्र श्रवणशब्दार्थत्वेन अभिमते तात्पर्यावधारणे तदप्राप्त्या तद्विधिनिरास्य सिद्धिप्रसङ्गात् आद्यः न भवति। आद्यः नाम वेदान्तश्रवणमात्रगोचरज्ञानं तन्न भवति। न द्वितीयः। द्वितीयः तात्पर्यावधारणं। तात्पर्यज्ञानस्य व्याख्यार्थावगतिकारणत्वे मानाभावेन दृष्टान्तस्य साध्यवैकल्यात्। दृष्टान्ते साध्यवैकल्यं दूषणम् आयाति। तात्पर्यज्ञानस्य वाक्यार्थावगतिकारणत्वे
मानाभाव तत्र तात्पर्यज्ञानस्य वाक्यार्थावगति कारणत्वे कश्चित् प्रमाणं नास्ति। ननु अहो विमलं जलं नद्या कच्छे महिषश्चरति इत्यत्र नद्याः कच्छे न अन्वये तात्पर्यं जलेन वा इति तात्पर्यसंशये जलेन अन्वये तात्पर्यं नास्ति इति तद्व्यतिरेकनिश्चये च जलनदी संसर्ग गोचर वाक्यार्थः अवगत्यभावात् यत् संशय व्यतिरेकनिश्चयौ यत् प्रतिबन्धकौ तन्निश्चय तद्धेतुः। तो अस्मिन् वाक्ये अहो विमलं जलं नद्याः कच्छे महिषश्चरति। अस्मिन् वाक्ये नद्याः कच्छेन अन्वये तात्पर्यं जलेन वा इति तात्पर्य संशये। कच्छे अत्र तात्पर्यं भवति जले वा साक्षात् तात्पर्यं भवति इति संशयः आयाति। जलेन अन्वये तात्पर्यं नास्ति इति व्यतिरेकनिश्चये च जलनदी संसर्ग गोचरवाक्यार्थावगत्यभावात् तत्र जलनदी इत्यादि संसर्गः येन बुद्धिगोचरः स्यात् तादृशस्य वाक्यस्य अवगतिः अत्र नास्ति। अतएव यत् संशय व्यतिरेक निश्चयो यत् प्रतिबंधको तन्निश्चयस्तद्धेतुः। यथा व्याप्ति निश्चयो अनुमिति हेतुः इति नियम प्रसूत अनुमानं तत्र मानम्। कीदृशं मानं? व्याप्ति निश्चयो अनुमिति हेतुः इति नियम प्रसूतम् अनुमानं तत्र मानं न च प्रयोजकत्वात् तात्पर्य संशय व्यतिरेक निश्चययोर वाक्यार्थज्ञानकरणत्वे अवश्याभ्युपगन्तव्ये अवश्याभ्युपगन्तव्ये लाघवात् एव कारणत्वेनाभ्युपगन्तुं युक्ता इति लाघवतर्कसत्त्वात्। तत्र वाक्यार्थ ज्ञान प्रतिबंधकत्व निर्वाहारार्थं तात्पर्य संशय व्यतिरेक निश्चयोः वाक्यार्थ ज्ञान प्रतिबंधकत्व निर्वाहार्थं तद उभय भावाद्वयस्य तद उभय विरोधिनः तात्पर्य निश्चयस्य वाक्यार्थ ज्ञानकरणत्वे अवश्य अभ्युपगन्तव्ये लाघवात् तात्पर्य निश्चयेव कारणत्वेन अभ्युपगन्तुं युक्त इति लाघवतर्कसत्त्वात्। न च वाच्यं तात्पर्यज्ञानं वाक्यार्थावगतौ कारणम् अङ्गीकुर्वतामपि कुर्वतापि समभिपदानाम् एकप्रतीति जनकत्वलक्षण एकप्रयोजनकत्वज्ञानमपि तत्र कारणम् अङ्गीकरणीयम्। अन्यथा रक्तः पटो भवति इत्यत्र रक्तगुणस्य विषयाकांक्षोत्थापनाभावप्रसङ्गात् रक्तगुणस्य पटान्वये तात्पर्यावगतौ अपि रक्तपदस्य केनचित् पदेन अन्विताविधाननीयमे अपि अयं रक्तो भवति पटो भवति इति तात्पर्य अन्विताविधानयोरुपपन्नत्वेन कांक्षोत्थापनस्य रक्तादि पदत्रय विषयिक प्रयोजनकत्वज्ञानेनैव निर्वाह्यात्। तथा च नदीपदस्य जलेन सहायक प्रयोजनकत्वज्ञाने सति तात्पर्य संशयादिना तदन्वयावगति प्रतिबंधो न प्रतिपन्न इति एक प्रयोजनकत्वज्ञाने सति अपि लोके हस्तेन दीर्घेण कुठारेण वृक्षं चिनत्ति इत्यत्र दीर्घेण कुठारेण दीर्घगुणस्य हस्तान्वये तात्पर्यं कुठारान्वये वा इति संदेहे कुठान्वये न तात्पर्यम् इति व्यतिरेकनिश्चये दैर्घ्यकुठार संसर्गावो इत्य अनुदयेन वेदेपि उपसद्भिश्चरित्वा मासमग्निहोत्रं जुहोति इत्यत्र मासगुणस्य उपसदन्वये तात्पर्यम् अग्निहोत्रान्वये वा
इति तात्पर्य संशये अग्निहोत्रम होमान्वये न तात्पर्यम् इति तद्व्यतिरेकनिश्चये च मासाग्निहोत्र होम संसर्गावगत्य अनुदयेन च तात्पर्य संशय व्यतिरेक निश्चयोः प्रतिबंधकत्व सिद्धे इति चेन् मूलतया उपन्यस्तस्य नियमस्य असिद्धेः तत्र प्रतिबंधकत्वं कारणीभूताभाव प्रतियोगित्वम् इति विवक्षायां व्याप्ति संशये तद् व्यतिरेक निश्चये च अनुदयस्य व्याप्ति निश्चय रूप हेतुत्वाभाव प्रयुक्ततया तद् अभावयोः अनुमति हेतुत्वे प्रमाणाभावेन दृष्टान्ते साधनवैकत्यात् अन्यस्यापि व्याप्ति ग्रहस्थानस्य अभावात् कार्यानु उत्पादनीयतत्वं प्रतिबन्धकत्वम् इति विवक्षायां व्याप्ति निश्चये प्रामाण्य संशय साधनवैकल्यात् अनुमति हेतुत्वे प्रमाणाभावेन दृष्टान्ते साधनवैकल्यात् अन्यस्यापि व्याप्ति ग्रहस्थानस्य अभावात् कार्या अनुत्पादनीयतत्वं प्रतिबन्धकत्वम् इति विवक्षायां व्याप्तिनिश्चये प्रामाण्य संशय व्यतिरेक निश्चययोः अनुमति प्रतिबन्धकत्वेपि तत् प्रामाण्य निश्चयस्य अनुमति हेतुत्व अभावेन तत्र व्यभिचारात् प्रवर्तक ज्ञान प्रामाण्य संशय व्यतिरेक निश्चययोः प्रवृत्ति प्रतिबंधकत्वेपि तत् प्रामाण्य निश्चयस्य प्रवृत्ति हेतुत्व अभावेन तत्रापि व्यभिचाराश्च द्वैतावता प्रामाण्य निश्चयस्य अनुमति हेतुत्वाभाव अनुमतिः अनुमानस्य अनुमिति अनुदयस्य व्याप्ति निश्चय रूप हेतुत्वाभाव प्रयुक्त अनुमति अनुमानस्य एतावता निरसनं प्रवर्तक ज्ञान प्रामाण्य संशय व्यतिरेक निश्चयो प्रवृत्ति प्रतिबंधकत्वेपि तत् प्रामाण्य निश्चयस्य प्रवृत्ति हेतुत्वाभावेन तत्रापि व्यभिचारात् अनुमाने न च वाच्यं यत्र कृष्यादि प्रवृत्तो प्रामाण्यं निश्चय हेतुता नास्ति तत्र संशयस्य प्रतिबंधकत्वम् अपि नास्ति तत्र तदस्ति बहुवित्त व्यवसाय व्ययास बहुवित्त व्यय आयास साध्य प्रवृत्तौ व्यय आयास साध्य प्रवृत्तौ तत्र प्रामाण्य निश्चयस्य हेतुता इष्यते एव अतो न क्वापि व्यभिचार इति यत् प्रवृत्ति हेतुत्वाभावेन तत्र प्रामाण्य निश्चये अनुमाने अनुवितुल्ये प्रमाणाभावेन दृष्टान्ते साधनवैकल्यात् अन्यस्य व्याप्तिग्रहस्थाभावात् यत् व्याप्तिनिश्चये प्रमाणाभावः यत्र प्रोक्तं तत्रापि व्यभिचारः हेतुत्वाभावेन तत्रापि व्यभिचारात् च न च वाच्यं यत्र कृष्यादिके तत्र व्यभिचारः यत् कृष्यादि प्रवृत्तौ प्रामाण्य निश्चयस्य हेतुता नास्ति संशयस्य प्रतिबंधकत्वम् अपि नास्ति यत्र तदस्ति बहुवित्त व्ययासादि बहुवित्त व्यय आसादि व्यय आयास साध्य प्रवृत्तौ तत्र प्रामाण्य निश्चयस्य हेतुता इष्यते एव अतो न क्वापि व्यभिचारः प्रामाण्य निश्चय तत् प्रामाण्य निश्चयादि परंपरांतरगत यत्किंचित् निश्चय गोचर प्रामाण्य संशये तद व्यतिरेक निश्चये वा सति तथा भूत प्रवृत्ति अनुदयेन तयोः प्रतिबंधकत्वेपि तत् प्रामाण्य निश्चय परंपरायाः तद हेतुत्वाभावेन व्यभिचारात् तस्यास्तद हेतुत्वे अनवस्थानात् उक्त नियम मूला अनुमान बलेन
कर्म ब्रह्म उक्त नियम मूल अनुमान बलेन कर्म भाग तात्पर्य निश्चय कर्म ब्रह्म भाग तात्पर्य निश्चयोः स्वर्ग मोक्ष पर्यंत हेतुत्वापेश्च। कर्म ब्रह्म भाग तात्पर्य निश्चयोः अपि च तात्पर्य संशयस्य वाक्यार्थावगति प्रतिबंधकत्वम् अंगीकुरुतापि वाक्यार्थावगति प्रतिबंधकत्व अंगीकुरुतापि तात्पर्य संशय संशयात् प्रागेव नद्यादिपदस्य उभयतो योजनास्मरणात् उभयथापि वाक्यार्थावगतिः नद्यादिपदेः अन्य कोटिद्वयोः उपस्थिति अभावेन किं नदी जल संसर्गे तात्पर्यम् उतः नदी कच्छ संसर्गम् इत्यादि संशया योगात्। न च नदी कच्छ जलेषु जलनदी कच्छेषु पदस्मारितेषु नद्याः कच्छ जल संसर्गावगमो मनसा एव स्यात् इति वाच्यम्। उभयथा वाक्यार्थः स्फुरति क्व तात्पर्यम् इति न निश्चीयते इति सकललोकसिद्ध व्यवहारानुसारेण वाक्यजन्य संसारावगमयोरेव सिद्धे संशये कोटिद्वय समर्पकत्वस्य अंगीकर्तव्यत्वात् अन्यथा विमलं नद्या जलं कच्छे महिषश्चरति। विमलं नद्याः जलं कच्छे महिषश्चरति इत्यत्रापि नद्यादिपदार्थस्मृतिरूप कारणवशात् मानसं नदीजलयोर इव नदीकच्छयोरपि संसर्गज्ञानं जायेत। न चात्र नदीपदस्य कच्छपदसन्निधानाभावात् न नदी कच्छ संसर्गज्ञानं जायत इति वाच्यम्। नदीपदस्य कच्छपद संसर्ग जायत आसक्तिर्वाक्यार्थज्ञान एव उपयुक्तत्वेन आसक्ति प्रमाणं भवति। आसक्तिः किं लक्षणम्? आसक्ति प्रमाणं सन्निकर्षेण सन्निधेवशात् आसक्तेः वाक्यार्थ ज्ञान एव उपयुक्तत्वेन मानसंसर्गज्ञाने तदुपयोगा भावात् आसक्ति प्रमाणं केवलं वाक्यार्थ ज्ञान एव उपयुज्यते। मानस संसर्ग ज्ञाने आसक्तेः उपयोगः नास्ति। पदजन्य पदार्थ स्मृति अनंतर ये आसक्तिरेव भवति। तत्र प्रयोज्यवृद्धः प्रयोजकवृद्धं दीयताम् इति उक्ते सति कपाटं दीयताम् इति यत् ज्ञानं जन्यते। दीयताम् इति उक्ते सति कपाटं दीयताम् इति आसक्ति इत्यस्य कश्चित् उदाहरणं ज्ञायते भवता? भवतु नाम आसक्ति केवलं वाक्यार्थ ज्ञाने एव उपयुज्यते। मानस संसर्ग ज्ञाने तस्य उपयोगः न भवति। पदजन्य पदार्थ स्मृत्यनंतर भावी मानस संसर्ग ज्ञाने तदुपयोग कल्पने सर्वत्रापि तत्सहकारी विशेष युक्तेन तु मनसैव संसर्ग ज्ञानम् इति वक्तुं शक्यत्वेन प्रमाणान्तर विलोपापत्तेः। यदि एवं कश्चित् ब्रूयात् मानसे संसर्ग ज्ञानं भवति आसक्तिः तत् पदजन्य पदार्थ स्मृति अनंतर भाविमान संसर्ग ज्ञाने तदुपयोग कल्पनेन मानस ज्ञाने भी आसक्तिर्भवति इति तु तत्र प्रमाणान्तर विलोपापत्तेः। संसर्ग ज्ञानम् इति वक्तुं शक्यत्वेन मनसैव संसर्ग ज्ञानं भवति इति न वक्तव्यम्। वेदवाक्यार्थानां प्रमाणान्तरतः प्राप्ति अहितत्वेन अभ्युपगतानां वेदवाक्येभ्य एव प्रथमम् उपस्थितेः सर्वत्र वक्तव्यत्वेन तेषु दृश्यमानस्य तात्पर्य संशयस्य निर्वाहार्थम् अपेक्षितयोः कल्पितवेदवाक्यार्थ ज्ञानयोः पूर्वपक्षसिद्धान्तावलम्बी न्याय उपष्टब्ध वाक्यजन्य पूर्व पक्ष सिद्धांतावलंबी न्याय उपष्टब्ध
वाक्यजन्यत्वस्य एव अवश्यम् अङ्गीकर्तव्यत्वात् च तथा च तात्पर्यसंशयकारणीभूतवाक्यार्थज्ञाने व्यभिचारेण तात्पर्यनिश्चयस्य अकारणत्वनिश्चयात् बाधितविषयम् अनुमानम् इति न तेन तात्पर्यनिश्चयस्य वाक्यार्थज्ञानकारणत्वसिद्धिः। यथा व्याप्य कोटि अंतर्गत तात्पर्य संशय कारणे वाक्यार्थ ज्ञाने व्यभिचारः। व्याप्य कोटि अंतर्गत तात्पर्य संशय कारणे वाक्यार्थ ज्ञाने व्यभिचारः। एवं पक्षीकर्तव्य तात्पर्य निश्चय कारणेपि तस्मिन् व्यभिचारः। अस्मिन् अर्थे वाक्यस्य तात्पर्यम् इति ज्ञानं हि वाक्यार्थावच्छिन्न तात्पर्य विषयं वाक्यार्थ ज्ञानम् अपेक्षते। यद्यपि लोके क्वचित् वाक्यात् अन्यतोऽपि संभवति, तथापि अप्राप्त विषये वेदे वाक्यादेव तदिष्टव्यम्। सामान्यतो लोके क्वचित् वाक्याद् अन्यतोऽपि संभवति तात्पर्यम्, तथापि अप्राप्त विषये वैदिके तु अप्राप्त विषये वेदे वाक्यादेव तत् इष्टव्यं तात्पर्यं। सामान्यतो वाक्यार्थावच्छिन्न तात्पर्य ज्ञानं कारणं न तु विशेषता इति चेत् तर्हि वाक्यार्थविशेषावच्छिन्न तात्पर्य संशय व्यतिरेक निश्चययोः वाक्यार्थावगतौ प्रतिबन्धकत्वेपि तन्निश्चयस्य तत्र हेतुत्वं नास्ति इति तत्रैव उपन्यस्त नियमस्य विचारः। तस्मात् उक्त नियमम् अभ्युपगच्छता तद्व्यभिचार परिहारार्थं वाक्यार्थ विशेषावच्छिन्न तात्पर्य निश्चय एव वाक्यार्थ विशेष अवच्छिन्न तात्पर्य निश्चय एव वाक्यार्थ कारणत्वेन समर्थनीय इति तत्र कारणत्व परिपन्थी सुस्थो विचारः। तत्कारणत्व परिपन्थी व्यभिचार वाक्यार्थ विशेषावच्छिन्न तात्पर्य निश्चय एव वाक्यार्थ ज्ञान कारणत्वेन समर्थनीयः तत्कारण परिपन्थी सुस्थो विचारः। यथा तात्पर्य ज्ञान कारणे वाक्यार्थ ज्ञाने व्यभिचारः तथा तात्पर्यानुमानक उपक्रमादिलिंग ज्ञान कारणे भी तस्मिन् व्यभिचारः। कारणत्व परिपन्थी कारणस्य अवरोधकः व्यभिचारः समीचीनं श्रेष्ठतरम्। वेदेपि उपक्रमादिलिंगाधीनं तात्पर्य ज्ञानं विष्यते तानि च षडपि लिंगानि वाक्यार्थ ज्ञानाधीन उन्मेषाणि। सर्वाणि उपक्रमोपसंहार इत्यादि षड्विध वाक्यानि लिंगानि षड्लिंगानि वाक्यार्थ ज्ञानाधीन उन्मेषाणि। येषाम् उन्मेषः वाक्यार्थ ज्ञानाधीनं भवति। तथा हि येन अर्थेन उपक्रम्यते तेनैव उपसंहार उपक्रमोपसंहार ऐक्यरूपम्। उपक्रमोपसंहार उक्तस्यैव अर्थस्य पुनः ये उपसंहार उपक्रमोपसंहारः द्वितीयः भवति अपूर्वता, तृतीयः भवति अनुगुणता फलम, चतुर्थः अर्थवादः, पंचमः सर्वाण्येतानि लिंगानि उपक्रम उपसंहारः अभ्यासः अपूर्वता अर्थवादः फलम अर्थवादः। एवं षड्लिंगानां श्रुतिषड्लिंगानां
उक्तार्थोपपादकतया वेदेन निबध्यमाना न्यायविधिर्ऊयमाना वा युक्तिरुपपत्तिभिः सर्वाण्येतानि लिङ्गानि वाक्यार्थावगति अधीन ज्ञानानीति स्पष्टमेव। तत्रापि वाक्यार्थज्ञाने तात्पर्यज्ञानस्य कारणत्वाभ्युपगमे तदर्थम् अप्युपक्रमादि अन्यतमलिङ्गेन अन्वेषणावश्यं भावात् अनवस्था स्यात्। अत्र यदि वाक्यार्थज्ञाने तात्पर्यज्ञानस्य कारणत्वाभ्युपगमे विपरीतेन यदि वाक्यार्थज्ञाने कारणं तात्पर्यज्ञानस्य वाक्यार्थज्ञानं तात्पर्यज्ञानस्य कारणत्व अभ्युपगमे फलम् तदर्थम् अपि उपक्रमादि अन्यतमलिङ्गान्वेषणा अवश्यं भावात् अनवस्था स्यात्। तत्र अनवस्थादोषः भविष्यति। लिंगान्वेषणात् उपक्रमादि अन्यतमलिङ्गान्वेषणा अवश्यं भावात्। तत्र श्रुतिषड्लिङ्ग लिंगं विना तत्र तात्पर्यनिश्चयः न भविष्यति। यदि तात्पर्यज्ञानस्य वाक्यार्थज्ञाने कारणत्वं स्यात् तत्र अनवस्थादोषः आयाति। तस्माद् अनुमानमूलव्याप्त्यसिद्धेर् अनुमानस्य बाधितविषयत्वात् च न तेन तात्पर्यनिर्णयस्य वाक्यार्थज्ञानकरणत्वसिद्धिः। अनुमानमूलव्याप्ति तस्मात् अनुमानस्य बाधितविषयत्वात् निर्णयस्य वाक्यार्थज्ञानकरणत्वसिद्धिः। वाक्यार्थज्ञानकरणत्वसिद्धिः तात्पर्यनिर्णय न तेन तात्पर्यनिर्णयस्य वाक्यार्थज्ञानकरणत्वम् इति सिद्ध्यति। अतो दृष्टान्तस्य साध्यवैकल्येन व्याप्यसिद्ध्या विषयबाधाच्च मूलानुमानम् अपि अयुक्तम्। दृष्टान्तस्य साध्यवैकल्येन दृष्टान्तः अत्र किम् आसीत्? दृष्टान्तस्य भेद नद्या कच्छजलसंसर्गा मनसैव दृष्टान्तः न अन्यः कश्चित् दृष्टान्तः। विमलं जलं नद्याः कच्छ विमलं नद्या जलं कच्छे महिषश्चरति। अच्छा, हेतु विशेषण वैयर्थ्यात् च हेतु दृष्टान्तस्य साध्यवैकल्येन व्याप्यसिद्ध्या विषयबाधाच्च मूलानुमानम् अपि अयुक्तम्। हेतु विशेषण वैयर्थ्यात् च तात्पर्यावधारणम् अर्थावगति साधनम् अभ्युपगच्छतु लौकिकवाक्यार्थावगतौ अपि तत्साधनम् एव इति किं शास्त्रविशेषणेन इति अत्र उच्यते। तात्पर्यज्ञानस्य वाक्यार्थज्ञाने कारणत्वाभावेऽपि अयमेव वाक्यार्थः इति अवधारणे तात्पर्यसंशयानन्तरम् अनन्तरभाविनी कारणत्वम् अस्ति। स्पष्टम्? तात्पर्यज्ञानस्य वाक्यार्थज्ञाने कश्चित् कारणत्वं नास्ति। एवं सति अपि अयमेव वाक्यार्थः इति अवधारणे तात्पर्यसंशयानन्तरभाविनी कारणत्वम् अस्ति। तात्पर्य अवधारणे तात्पर्यं निर्णेतव्यं षड्लिङ्गादिभिः। तात्पर्यसंशयानन्तरं साधनत्वेन वाक्यार्थः अयमेव वाक्यार्थः इति अवधारणं भवति। तत्र तात्पर्यज्ञानस्य कारणत्वं सिद्ध्यति। अनेकविधियोजना स्फुरणादिना अनेकधा वाक्यार्थस्फुरणेन अनेकधा वाक्यार्थज्ञानोदये सति लोके वक्त्राभिप्रायान्वेषणेन
न्यायान्वेषणेन च क्वचिदर्थे तात्पर्यनिर्णयानन्तरम् अयमेव वाक्यार्थः इत्यवधारणोत्पत्तेः अनुभवसिद्धत्वात्। अत्र उदाहरणम् अनेकविषयविध योजना स्फुरणादिना अनेकविधवाक्यार्थानां वाक्यार्थानि सम्भवन्ति, वाक्यार्थाः सम्भवन्ति। वाक्यार्थज्ञानोदये सति लोके वक्तृ अभिप्राय अन्वेषणेन वेदे न्यायान्वेषण। लोके वक्ता वक्तुः किमभिप्रायं कस्यचित् उक्तस्य पदस्य तात्पर्यनिर्णये वक्तुः किमभिप्रायं, वक्तुः कोऽभिप्रायः इति अन्वेषणेन और वेदे न्यायान्वेषणेन। क्वचिदर्थे तात्पर्यनिर्णयानन्तरम् अयमेव वाक्यार्थ इवधारणोत्पत्तेः अनुभवसिद्धत्वात्। वादिना अत्र पूर्वपक्षः भवति लोके तद्वद् वेदेपि केषाञ्चित् क्वचिदर्थे वाक्यार्थस्य अवधारणार्थं तात्पर्यनिर्णयानन्तरम् एव अयं वाक्यार्थः इति निश्चयते। तेन एव तात्पर्यनिर्णयस्य वाक्यार्थनिर्णयः वाक्यार्थनिर्णयस्य तात्पर्यनिर्णयः कारणम् इति सिद्ध्यते। अत्र यद्यपि वाक्यार्थत्वं न वाक्यजन्यप्रतीति विषयत्वं, वाक्यार्थत्वं नाम वाक्यजन्यप्रतीति विषयत्वं न भवति। तात्पर्यविषयेपि प्रतीति सत्त्वेन अयमेव वाक्यजन्यप्रतीति विषय इत्यवधारणा योगात्। वाक्यार्थे वाक्यजन्यप्रतीति विषयः एव वाक्यार्थः न भवति। तद्वत् वाक्यजन्यप्रतीति विषयः तात्पर्यः न भवति, तात्पर्यं न भवति। नापि तज्जन्यप्रमिति विषयत्वं तात्पर्येण तात्पर्यजन्यं यत् प्रमिति विषयत्वं भवति तच्च तात्पर्यजन्य प्रतीति विषयत्वं न भवति, विषयः न भवति। श्वेतो धावति इति वाक्यात् समीपे धावति शुनके वा इतो धावति इति ज्ञानस्य तत्रैव धावति। श्वेताश्वे श्वेतो धावति, श्वेतो धावति इति वाक्यात् समीपे धावति शुनके श्वा इतो धावति इति ज्ञानस्य धावति तत्रैव धावति श्वेताश्वे श्वेतो धावति इति ज्ञानस्य अश्वज्ञानं भवति इति ज्ञानस्य उदये सति उभयोरपि ज्ञानयोः प्रमात्वेन क्वचिदर्थे तात्पर्यनिर्णयेन अयमेव वाक्यजन्यप्रतिविषयः इति अवधारणा योगात्। किन्तु वाक्य ये प्रसंगाः सम्यक् अधिगम्यते भवता। अत्र तात्पर्यनिर्णयः अर्थज्ञाने कारणं यद्वा अर्थज्ञाने कारणं न वा इति अत्र शास्त्रार्थः चलति। उद्देश्यत्वं तत्शेष्यत्वम् अध्ययनसंस्कृतस्वाध्यायस्य क्वचन शेषिणी विनियोगाकांक्षायां लिंगात् सामान्यतो अर्थज्ञाने विनियोगावगमे सति उपक्रमादिलिंगैर्विशिष्य यस्य वाक्यस्य यत्रार्थे तात्पर्यम् अवसितं तदर्थज्ञाने तस्य विनियोगो विशिष्य अवगम्यते। तस्य ज्ञाने यस्य वाक्यस्य यत्रार्थे तात्पर्यम् अवसितं तदर्थज्ञाने तस्य विनियोगः विशिष्य अवगम्यते। लोकेऽपि वक्तृभिप्रायतः क्वचिदर्थे वाक्यस्य तात्पर्यावगमे सति तज्ज्ञानमेव तस्योद्देश्यं शेषी इत्यवसीयते। अर्थान्तरज्ञानं तेन जातमपि न तदुद्देश्यम्। यथा जामात्र भोजनम् उद्दिश्य कृतेन सूपेन कदाचित् सूपपाक अप्रयोजकस्य अतिथेर्भोजनम् अपि निवर्तत इत्येतावता तद्भोजनं सूपपाकस्य नोद्देश्यम्।
जामात्र भोजनम् उद्दिश्य यत्र जामात्र भोजनं भवति तत्र सूपपाक अप्रयोजकस्य अतिथेः भोजनमपि निर्वर्तत इत्येतावता तद्भोजनं सूपपाकस्य नोद्देश्यम्। तत्र सूपपादके किम् अर्थान्तरज्ञानं तेन जातम् अपि न उद्देश्यं। यदा ओदनं भुक्ते इत्यादि तत्र किं भक्तं अश्नाति, यत्किमपि अश्नीयते तस्य भक्तम् इति एव नाम भवति। तो अर्थान्तरे जामात्र भोजन इति प्रसंगे किं भवति, अर्थान्तरज्ञानं तेन जातमपि न तद्उद्देश्यं। जामात्र भोजनम् उद्दिश्य जामात्र भोजनम् इति पदेन सूपपाकादि प्रयोजकस्य अप्रयोजकस्य सति अपि अतिथभोजनं तावत् न निवर्तते इत्येतावता तद्भोजनं सूपपाकस्य नोद्देश्यम्। एवं च स्वविषयोपात्त अवगतिसाधनम् इति साध्यनिर्देशस्य श्रवणविशेषणस्य विषयेण शास्त्रेण यदुपात्तं प्रतिपादितं तज्जनितज्ञानविषयीकृतम् इति यावत् तद्विषया यावगतिः अयमेव वाक्यार्थः इत्यवधारणरूपा तात्पर्यसंशये सति तन्निर्णयानन्तरं भावी द्वितीयज्ञानं तत्साधनम् इत्यर्थः। अतो न दृष्टान्ते साध्यवैकल्यमपि वैकल्यं नापि पक्षे साध्यस्य वादः आत्मावगतिसाधनत्वेन श्रवणे विधिमङ्गीकुर्वतामपि वेदान्तवाक्यानाम् आत्मा एव अर्थ इति अवधारणरूपगतिसाधनत्वेन तत्र विधिरङ्गीकर्तव्यः। आत्मा अवगतिसाधनत्वेन श्रवणे विधिमङ्गीकुर्वतामपि वेदान्तवाक्यानाम् आत्मैव अर्थ इत्यवधारणरूपावगतिसाधनत्वेन एव तत्र विधिरङ्गीकर्तव्यः। विधि वेदान्तवाक्यानाम् आत्मैव अर्थ इति अवधारणरूप अवगतिसाधनत्वेन एव वेदान्तवाक्यानां विधिः अत्र अङ्गीकर्तव्यः। तात्पर्यसंशयात् प्रागपि वेदान्तवाक्येभ्यो अङ्गाध्ययनबलात् आत्मावगतिसद्भावेन तन्मात्रे इच्छोदया संभवात्। तन्मात्रे आत्मार्थे अस्मिन् अवधारणार्थे ततश्च विधिविषयत्वाभिमतस्यैव अनुमानतः प्राप्तेर् न तस्मिन् अपूर्वविधेरवकाशः इति संगच्छत एव। इदानीं सिद्धान्तितं यत् तत्र केवलं यावत् स्वरूपावगतिसाधनत्वेनैव ईदृशी स्वरूपावगतिः वेदान्तवाक्यानाम् आत्मैव अर्थ इत्येव धारणरूप अवगतिसाधनत्वेन तत्र विधिरङ्गीकर्तव्यः। तात्पर्यसंशयात् प्रागपि वेदान्तवाक्येभ्यो अङ्गाध्ययनबलात् आत्मावगतिसद्भावेन तन्मात्रे उच्छोदय संभवात् ततश्च विधिविषयत्वाभिमतस्य एवनुमानस्य प्राप्तेः तस्मिन् पूर्वविधेरवकाशः इति प्राप्तेर्न तस्मिन् अपूर्वविधेरवकाशः इति संगच्छत एव। तत्पाद्ये श्रवणत्वादि इत्येतावान् हेतुः न भवति। यल्लौकिकं वाक्यं केनचिदेव श्रुतं भक्तुरेवोपदेशेन तात्पर्यनिश्चयोऽपि न जातः न तु तात्पर्यनिश्चयात् पूर्वं तत्संशयः तदनन्तरं वाक्यार्थावधारणं वा तत्र तात्पर्यनिश्चये व्यभिचारात्। लौकिकेभ्यः वाक्येभ्यः येषां वेदान्तवाक्यानां वैलक्षण्यम् एतावता प्रतिपादितम्। अस्मिन् अर्धे तावत् विधिः इति विधि भवति और अपूर्व विधि तो नास्ति, न संगत। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरुगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे। नारायण राम जी जी आस्मि स्वामी भवामि स्वामी पद कुट्सापुणमन्त्री स्वामी पद आस्मि। ये केवलं प्रथमे भागे जिज्ञासाधिकरणे किंचित जटिलं वर्तते। जी जी बुद्धो आयाति स्वामी पद किंचित विचारः चलति बहु आयाति तदनन्तरं प्राञ्जलं भवति।
जी स्वामीपद पुरुषः प्रणमामि। नाराज ओम। प्रणमामि श्रीचरण। बात